इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। भारतीय निर्वाचनायोगेन अद्य उपराष्ट्रपतेः निर्वाचनाय तिथेः घोषणा विहिता। सितम्बर मासस्य 9 दिनाङ्के मतदानं भविष्यति। विभिन्न विषयेषु विपक्षस्य कोलाहलादनन्तरं संसदः उभयसदनयोः कार्यजातं दिवसपर्यन्तं स्थगितं जातम्। राष्ट्रपतिः द्रौपदी मुर्मू IIT-ISM धनबाद इत्यस्य स्नातक विद्यार्थिनः विकसित भारतस्य लक्ष्यं साधयितुम् उत्प्रेरकरूपेण कार्यं कर्तुं प्रार्थयत। भारत पाकिस्तानयोः मध्ये संघर्ष विराम विषये सर्वकारेण कस्यचिदपि अन्यदेशस्य मध्यस्थता पूर्णतया निराकृता। अपि च मकाओ ओपन बैडमिण्टन प्रतियोगितायां लक्ष्यसेनः चीनदेशस्य झूचुआन चेन इत्येनं पराजित्य मकाओ ओपन क्रीडायाः पुरुष एकलवर्गस्य उपान्त्यचक्रं प्राविशत्। अथ वार्ताः विस्तरेण। भारतीय निर्वाचनायोगेन अद्य उपराष्ट्रपतेः निर्वाचनाय तिथेः घोषणा विहिता। एतदर्थं सितम्बर मासस्य 9 दिनाङ्के मतदानं भविष्यति। गतमासे उपराष्ट्रपतिः श्रीजगदीप धनखडः स्वपदात्यागपत्रं दत्तवान् आसीत्। एतद्धि 17तमम् उपराष्ट्रपतिनिर्वाचनं भविष्यति। उपराष्ट्रपतिः निर्वाचकमण्डलेन निर्वाचितः भवति, यस्मिन् लोकसभायाः राज्यसभायाश्च सदस्याः भवन्ति। निर्वाचनायोगस्यानुसारम् अगस्त मासस्य 7 दिनाङ्के अधिसूचनायाः एतस्याः प्रकाशनं भविष्यति। अभ्यर्थिनः अगस्त मासस्य 21 दिनाङ्कपर्यन्तं नामाङ्कनानि कर्तुं शक्नुवन्ति। 22 दिनाङ्के एतेषां परीक्षणं भविष्यति, तथा च निवृत्तेः अन्तिमतिथिः 25 भविष्यति। मतानां गणना परिणामानां च घोषणा मतदानस्य दिने एव भविष्यति। विभिन्न विषयेषु विपक्षस्य कोलाहलादनन्तरं संसदः उभयसदनयोः कार्यजातं दिवसपर्यन्तम् अद्य स्थगितं सञ्जातम्। राज्यसभायाः कार्यं पूर्वं 12 वादनपर्यन्तं, पश्चाच्च सम्पूर्णदिनाय स्थगितम्। अपराह्ने 12 वादने प्रथमस्य स्थगनस्य अनन्तरं यदा राज्यसभायाः कार्यजातं समारब्धं, तदा विपक्षस्य सदस्याः पुनः बिहारराज्ये निर्वाचकसूच्यां विशेषगहनसंशोधनस्य विषये चर्चासहितेषु विभिन्नेषु विषयेषु घोषान् कर्तुं प्रारब्धवन्तः। ततः परं पीठासीनाधिकारी श्रीघनश्याम तिवारी इत्येषः प्रश्नोत्तरकालं चालयितुं प्रायतत, परन्तु विपक्षस्य कोलाहलात् कार्यजातं विघ्नितं जातम्। यदा कोलाहलः अन्ववर्तत, तदा सभापतिः सभां दिनपर्यन्तं स्थगितवान्। कोलाहलस्य मध्ये केन्द्रीय इलेक्ट्रॉनिक्स तथा IIT मन्त्री श्री अश्वनी वैष्णवः डिजिटल व्यक्तिगत दत्तांश संरक्षणस्य DPDP अधिनियम इत्यस्य कार्यान्वयन सम्बद्धस्य प्रश्नस्य उत्तरम् अयच्छत्। तत्प्राक् प्रातः 11 वादने यदा सभायाः कार्यं प्रारब्धं, तदा उपसभापति श्रीहरिवंशः बिहारराज्ये मतदातृसूच्यां विशेषगहनसंशोधनस्य विषये चर्चां कर्तुं विपक्षस्य आग्रहस्य विषये अवदत् यत् सः अस्मिन् विषये चर्चां कर्तुं न अनुमन्यते, यतः निर्वाचन आयोगः संवैधानिकनिकायः वर्तते, अपि च अयं विषयः न्यायालये विचाराधीनः वर्तते। सः विपक्षस्य सदस्यान् अपि प्रार्थयत् यत् ते पुनः स्वस्थानानि गत्वा सभायाः कार्यजातं सम्यक्तया चालयितुं सहयोगं कुर्वन्तु इति। यदा कोलाहलः अन्ववर्तत, तदा उपसभापति मध्याह्ने 12 वादनपर्यन्तं सभां स्थगितवान्। विभिन्नेषु विषयेषु विपक्षस्य कोलाहलात् लोकसभायाः कार्यजातम् अपि बाधितम् अभवत्। अपराह्ने 2 वादने प्रथमस्य स्थगनस्य अनन्तरं यदा सभा पुनः समागता, तदा विपक्षदलानां सदस्याः बिहारराज्ये SIR इति विषये चर्चां याचितुं घोषान् कर्तुम् आरभन्त। अध्यक्षस्थाने स्थितेन कृष्णप्रसाद तेन्नेटी इत्यनेन गोवा राज्यस्य विधानसभाक्षेत्रेषु अनुसूचित जनजातीनां प्रतिनिधित्वस्य पुनः समायोजनस्य विषये चर्चायै अनुमतिं दातुं विरोधिनः सदस्याः प्रार्थिताः। केन्द्रीय विधि न्यायमन्त्री अर्जुनराम मेघवालः अपि अकथयत् यत् एतत् अनुसूचित जनजातीनां हितसम्बद्धं महत्वपूर्णं विधेयकं वर्तते। परन्तु विपक्षस्य सदस्याः कार्यजातं बाधितवन्तः। यदा एतत् अन्ववर्तत तदा सभा दिवसपर्यन्तं स्थगिता।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। कर्णाटक दुष्कर्म प्रकरणे बेंगलुरुनगरस्य विशेष न्यायालयेन अद्य जेडीएस इत्यस्य नेता तथा च पूर्व संसद सदस्यः प्रज्वल रेवन्ना इति दोषी निर्णीतः। अतिरिक्त नगर नागरिक सत्र न्यायाधीशः श्री संतोष गजानन भट्टः रेवन्नां दुष्कर्मणः यौनोत्पीडनस्य आपराधिक भीति प्रदर्शनस्य च दोषी अमन्यत। श्वः दण्डादेशः अपेक्षितः वर्तते। रेवन्ना द्वारा परिवारस्य परिचारिकया सह वारं दुष्कर्म कृतमासीत्। कोविड-19 काले रेवन्ना इदं दुष्कृत्यम् आचरितवान्। राष्ट्रपतिः पदासीना श्रीमती द्रौपदी मुर्मू IIT-ISM धनबाद इत्यस्य स्नातक विद्यार्थिनः विकसित भारतस्य लक्ष्यं साधयितुम् उत्प्रेरकरूपेण कार्यं कर्तुं प्रार्थयत। राष्ट्रपतिः द्रौपदी मुर्मू वर्या अद्य झारखण्डस्य धनबाद नगरे भारतीय प्रौद्योगिकी संस्थानस्य भारतीय खनन विद्यालयस्य IIT-ISM इत्यस्य 54तमे दीक्षान्त समारोहे भागम् अगृह्णात्। राष्ट्रपतिः तान्त्रिक संस्थायाः स्थापनायाः 100 वैभवयुतवर्षाणां स्मरणार्थं विशिष्टं पोस्टल स्टाम्प इति अपि प्रकाशितवती। संस्थायाः गौरवपूर्णस्य इतिहासस्य प्रशंसां कुर्वती राष्ट्रपतिः द्रौपदी मुर्मू इत्येषा उत्तीर्णान् छात्रान् सरल समाधानैः सह समस्यानां समाधानार्थं संशोधनार्थं नवान्वेषणैः सह नूतन प्रणालीं प्रौद्योगिकीय प्रगतिं च स्वीकर्तुं परामृष्टवती। सा अवोचत् यत् अत्याधुनिक प्रौद्योगिकीभिः सह बौद्धिक अभियन्त्रिणां निर्माणे IIT इत्यादि संस्थाः महत्वपूर्णां भूमिकां निर्वोढुं शक्नुवन्ति। अपि च मानवजातिं प्रति सर्वे करुणामयाः संवेदनशीलाः सहानुभूताश्च मानवाः भवेयुः इति। हरित भारतस्य निर्माणे राज्यस्य देशस्य विश्वस्य च कृते प्रकृत्याः किमपि हानिं विना सुस्थिर उपायान् अन्वेष्टुं च स्वकीय तान्त्रिक कौशलम् उपयुक्तुं सा छात्रान् प्राचारयत्। राष्ट्रपतिः अवदत् यत् भारतस्य बृहत्तमा शक्तिः तस्य विशाल मानव संसाधनानि सन्तीति। राष्ट्रपतिः सामान्यजनानां जनजातीयजनानां च समस्यानां समाधानार्थं प्रौद्योगिकी उपयोगेन जनजातीय उत्कृष्टता केन्द्रस्य स्थापनार्थं संस्थायाः प्रयत्नान् अपि प्राशंसत। सा आदिवासी जनानां कृते नूतन प्रथाः प्रवर्तितुं डिजिटल शिक्षण उपायान् प्रदातुं च संस्थास्याः दूरदृष्टिम् अपि प्राशंसयत्। तत्पूर्वं राष्ट्रपतिः संस्थाने स्थापितस्य अटल नवान्वेषण केन्द्रे सामुदायिक नवान्वेषण विषये आदिवासी महिलाभिः प्रदर्शितं प्रदर्शनम् अपि दृष्टवती। दीक्षान्त समारोहे केन्द्रीय शिक्षा मन्त्री श्री धर्मेन्द्र प्रधानः, राज्यपालः श्री संतोष गंगवारः, झारखण्ड राज्यस्य उच्च शिक्षा मन्त्री सुदिव्य कुमारः च उपस्थिताः आसन्। सिन्दूराभियानस्य समये सैन्यकार्याचरणान् स्थगयितुं वार्ताः प्रत्यक्षतया भारत पाकिस्तानयोः च सशस्त्रसेनयोः मध्ये अभवत् इति विदेश राज्यमन्त्री कीर्तिवर्धन सिंहः अद्य लोकसभायां सूचितवान्। सः अवदत् यत् युद्धविरामस्य अनुरोधः पाकिस्तानेन आरब्धः विद्यमान सैन्यमाध्यमैः च अभवत्। तृतीयपक्षस्य मध्यस्थतायाः विषये श्री सिंहः अवदत् यत् भारतं पाकिस्तानेन सह सर्वान् विषयान् द्विपक्षीयरूपेण एव साधयति। तस्मिन् अमेरिकीय राष्ट्रपतिना सह चर्चा अपि सम्मिलिता अस्ति। मकाओ ओपन बैडमिंटन प्रतियोगितायां लक्ष्यसेनः अद्य ईस्ट एशियन गेम्स डोम इत्यत्र चीनदेशस्य झुजुआन चेन इत्येनं 21-14, 18-21, 21-14 इत्यङ्कान्तरालेन पराजितवान्। सः मकाओ ओपन क्रीडायाः पुरुष एकलवर्गस्य उपान्त्यचक्रं प्राविशत्। निर्णायकस्पर्धायां स्थानं प्राप्तुं सः इंडोनेशिया देशस्य अल्वी फर्तन इत्येतं विरुध्य क्रीडिष्यति इति वार्ताः।